किं पुनस्तद्ब्रह्म यज्जिज्ञास्यम् उच्यते इत्यत्राह। तत्र शास्त्रसंगतिः अध्यायसंगतिः पादसंगतिः अनन्तराधिकरणसंगतिः इति सामान्यतः संगतयः उच्यन्ते। अत्र तु अधिकतया काण्डसंगतिः इति एका संगतिः भवति वेदान्तशास्त्रे। शास्त्रं वेदार्थविचाररूपम्। अत्र यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्त्वेन प्रविशन्ति तद्विजिज्ञासस्व तद्ब्रह्म इति वाक्यं विषयः। तादृश वेदार्थविचारः अत्र क्रियते इति कृत्वा शास्त्रसंगतिः। वेदान्तार्थविचारः अत्र क्रियते, उपनिषदर्थविचारः क्रियते इति कृत्वा काण्डसंगतिः। प्रथमाध्यायस्य समन्वयाध्यायः इति नाम। कारणवाक्यानां ब्रह्मणि समन्वयः इति समन्वयशब्दस्य अर्थः। अत्र यतो वा इमानि भूतानि जायन्ते इति वाक्यं कारणवाक्यं, तस्य वाक्यस्य ब्रह्मणि समन्वयः क्रियते इति कृत्वा प्रथमाध्यायसंगतिः अपि भवति। अयं पादः अयोगव्यवच्छेदपादः। शतप्रकाशिकायां उक्तमस्ति प्रथमपादस्य अयोगव्यवच्छेदः अर्थः। अनन्तरपादत्रयम् अन्ययोगव्यवच्छेदपदम्। अयोगव्यवच्छेदः अत्र क्रियते। शतप्रकाशिकायाम् एवम् उक्तमस्ति अयोगव्यवच्छेद विश्रान्तेः इत्युक्ते। अयोगव्यवच्छेद विश्रान्ते नाम जगत्कारणत्व अयोगः, अयोगशब्दार्थः। तस्य अयोगस्य व्यवच्छेदः क्रियते। जगत्कारणत्व अयोगः ब्रह्मणि नास्ति इत्युच्यते। अतः पादसंगतिः अपि भवति। अनन्तरं पेटिकासंगतिः। प्रथमपादस्य प्रथम अधिकरणद्वयम् एका पेटिका। ब्रह्मविषयक प्रतीति विचारः क्रियते। ब्रह्मविषयकप्रतीतिः सम्भवति न वा इति विचारः क्रियते। प्रथम अधिकरणेन सिद्धे ब्रह्मणि शब्दानां व्युत्पत्त्यभावात् ब्रह्मविषयकप्रतीतिः न सम्भवति इति शङ्कित्वा सिद्धे वस्तुनि व्युत्पत्तिः सम्भवति। अतः सिद्धब्रह्म बोधकशास्त्रस्य ब्रह्मबोधकत्वमस्ति इत्युक्तम्। द्वितीय अधिकरणेन सिद्धे व्युत्पत्तिः अस्तु, तथापि ब्रह्मणः लक्षणं नास्ति इति कृत्वा ब्रह्मविषयकप्रतिपत्तिः न सम्भवति इति शङ्कानिरसनं क्रियते। द्वाभ्याम् आदौ प्रतीति प्रजननं विहितम् सिद्धरूपे परस्मिन् अधिकरणसारः। इति मालायां व्युत्पत्त्यभावः प्रतिपत्तिदौस्थ्यम् इति। प्रथमतः व्युत्पत्त्यभावः खण्डितः, अनन्तरं प्रतिपत्तिदौस्थ्यं खण्डितम्। एतानि वै सूत्रचतुष्टयेन
अनारंभ मूलानि निराकृतानि इति उत्तरार्थे वर्तते। अन्येन सिद्धत्वम् अथा फलत्वम् इति अनन्तर अधिकरणद्वयस्य विषये उक्तमस्ति मध्ये। तदिदानीं नावश्यकम्। एवञ्च पेटिका संगतिरपि कथिता, अनंतर संगतिरपि कथिता। अनंतर संगतिं भगवान् स्वयमेव वदति। किं पुनस्तद्ब्रह्म यत् जिज्ञास्यम् उच्यते इत्यत्र आह इति। ब्रह्मस्वरूप ज्ञानं नास्ति चेत् सिद्धे व्युत्पत्तिः अस्ति चेदपि किं प्रयोजनं? स्वरूपं ज्ञातं चेदेव तत्र पदानां व्युत्पत्तिः उत्पादयितुं शक्यते। घट इति पदार्थः मया ज्ञातः, भवता ज्ञातः। अनन्तरं घटशब्दे प्रयुक्ते शाब्दबोधः भवति वा न वा इति विचारः। यदि घटशब्दार्थे एव न ज्ञायते चेत्, घट इति पदार्थः, घटशब्दार्थः इति न, घट इति वस्तु एव न ज्ञातं चेत् पदानां कथं घटबोधकत्वं भवेत्? ब्रह्मस्वरूप जिज्ञासा न भवितुमर्हति लक्षणाभावात् शङ्कायां। लक्षणम् आह सूत्रकारः जन्माद्यस्य यतः इति। जन्माद्यस्य यतः इति सूत्रम्। जन्मादीति सृष्टिस्थितिप्रलयम् तद्गुण संविज्ञानो बहुव्रीहिः इति। जन्म आदिः यस्य सः जन्मादिः, अथवा अत्र भाष्यरीत्या सृष्टिस्थितिप्रलयम् इत्यस्ति। नपुंसकलिङ्गप्रयोगः वर्तते। सृष्टिश्च स्थितिश्च प्रलयश्च तेषां समाहारः सृष्टिस्थितिप्रलयम्। जन्म आदिः यस्य तत् जन्मादि जन्मादि अस्य प्रपञ्चस्य यतः भवति सः भवति ब्रह्मशब्दार्थः सारः। अत्र भगवतः जन्मादि सृष्टिस्थिति प्रलयम् इति कुतः उक्तम्? सृष्टिस्थिति प्रलयः इति किल वक्तव्यम्? कुतः तथा उक्तम् इति चेत् सूत्रे एकवचनप्रयोगः कृतः, अतः अत्रापि एकवचनप्रयोगः कृतः। स्वयं भगवता तु सृष्टिस्थितिप्रलयः प्रवर्तन्ते इति अग्रे उच्यते। बहुवचने विरोधः कोऽपि नास्ति। सूत्रकारेण एकवचनप्रयोगः कृतः, अतः जन्मादि सृष्टिस्थितिप्रलयम् इत्युक्तम्। अत्र तद्गुणसंविज्ञानो बहुव्रीहिः इत्युक्तम्। अत्र तद्गुणसंविज्ञानो बहुव्रीहिः इति शब्दः वर्तते। तस्य अर्थः कः? समासे वर्तिपदार्थः इति कश्चित् पारिभाषिकः पदार्थः वर्तते, वैयाकरणैः उच्यते। तदनन्तरं मया उच्यते प्रथमतः बहुव्रीहिः द्विविधः, तद्गुणसंविज्ञानः अतद्गुणसंविज्ञानश्च। तद्गुणसंविज्ञान बहुव्रीहेः उदाहरणं सर्वादीनि सर्वनामानि। सर्व शब्दः आदिः येषान्तानि सर्वादीनि। सर्वनामानि कानि इति पृष्टे
सर्वप्रकृतेः प्रकृतेः शब्दः किल तद् सर्वशब्दोऽपि अन्तर्गतः तद्गुणसंविज्ञानः बहूनि लम्बकरणमानय स्वारस्यं लम्बकरणः इति कश्चित् लम्बः करणः यस्य सः लम्बकरणः तत्र लम्बकरणमानय इत्यत्र लम्बकरणशब्दः तद्गुणसंविज्ञानबहुलीः चित्रगुम् आनय इत्युच्यते तत्र चित्रगुशब्दः तद्गुणसंविज्ञानः नास्ति अतद्गुणसंविज्ञानः इति तद्गुणसंविज्ञानः इत्यस्ति सम् इति एकीकारे पूर्वमेव उक्तं समित्येकीकारे तं गुणञ्च एकीकृत्य ज्ञापयति विशेष्यं विशेषणञ्च एकीकृत्य ज्ञापयति एकीकरणं नाम किं तत्र गुणगुणिनोर अभेदो वा अस्माकं सिद्धान्ते तथा नास्ति गुणशब्देन विशेषणम् उच्यते तच्छब्देन विशेष्यम् उच्यते विशेष्यं विशेषणञ्च एकीकृत्य ज्ञापयति एकीकृत्य ज्ञापनं नाम एककार्यान्वितत्वेन ज्ञापनम् इदानीं पश्यन्तु सर्वादीनि सर्वनामानि विशेषणं सर्वशब्दः विशेष्यं किं भवति सर्वः आदिः येषान्तानि समासे विशेष्यत्वेन अन्यपदार्थः भवति अन्यपदार्थः समुदायः समुदायः सर्वनामशब्दवाच्यः भवति तदन्तर्गत सर्वशब्दः आदिशब्दश्च सर्वनामशब्दवाच्यः आदिशब्देन आदिपदेन यद्गृह्यते तत्सर्वमित्यर्थः वा लम्बकरणमानय इत्यस्ति तद् शुक्लप्रकाशिकायामेव उदाहृतमस्ति आनयने यथा वा पुरुषस्य अन्वयः तथा लम्बकरणस्यापि अन्वयः लम्बकरणं विहाय पुरुषस्य आनयनकर्मत्वं नास्ति तदेव अत्र उच्यते विशेष्यञ्च एककार्यान्वितत्वेन सह ज्ञापयति इत्यर्थः विशेषणं विशेष्यञ्च एककार्यान्वितत्वेन ज्ञापयति इत्यर्थः अतद्गुणसंविज्ञानबहुलीस्थले पश्यतु चित्रगुम् आनय इति चित्रायाः गोः आनयनकर्मत्वं नास्ति कश्चित् भवति चित्रगोः स्वामी तम् आनय इति वदति तं स्वामिनम् आनयति गावस्तु गृहे एव भवेयुः अतद्गुणसंविज्ञानबहुली इति शुकप्रकाशिकारीत्या अर्थः तत्र इदं तु व्याकरण अविरुद्धमेव परन्तु व्याकरणग्रन्थेषु इतोपि किञ्चित् विस्तारः वर्तते उत्तमस्वाभिरपि अन्यथा उक्तमस्ति किञ्चित् अत्र कश्चित् प्रश्नः जन्म आदिः यस्य समुदायस्य इत्युक्तौ बहुव्रीहेः
अन्यपदार्थप्रधानत्वम् इति नियमः वर्तते। यदि विशेषणस्यापि क्रियान्वयः उच्यते तर्हि बहुव्रीहे अन्यपदार्थप्रधानत्वं कथम्? अन्यपदार्थप्रधानत्वं नाम अन्यपदार्थः एव यदि क्रियायाम् अन्वयति तदानीमेव। यदि वर्तिपदार्थाः अपि अन्वीयन्ते तदा बहुव्रीहेः अन्यपदार्थप्रधानत्वम् इति कथम् इति प्रश्नः। वर्तिपदार्थः इति इदानीं ज्ञातं वा? वर्तिपदार्थ इत्यस्य अर्थः घटकपदार्थः इति चेत् तत्र उच्यते स्वपदवाच्यविशिष्टसमुदायस्य तत् समुदायिनो वा अन्यपदार्थतया विवक्षितत्वम् उक्ते। एवम् उच्यते स्वपदवाच्यविशिष्टसमुदायः। स्वं समासः तद्घटकपदम् जन्मपदम् आदिपदं वा तद्वाच्य विशिष्टः यः समुदायः सः समुदायः अन्यपदार्थः सः किल विवक्ष्यते। अतः बहुव्रीहे अन्यपदार्थप्रधानत्वे कापि हानिः नास्ति इति एतावत्पर्यन्तं वयमत्र स्वीकुर्मः। जन्मादि अस्य यतः अस्य तत्र भाष्यम् अचिन्त्य विविध विचित्र रचनस्य नियत देशकाल फलभोग ब्रह्मादि स्तंभ पर्यंत क्षेत्रज्ञ मिश्रस्य जगतः इत्यस्ति। यतो वा इमानि भूतानि जायन्ते इत्यस्ति किल। तत्र भूतशब्देन कार्यवर्गः उक्तः। भूतशब्देन कार्यवर्गः उक्तः। तर्हि इमानि इति कुतः उक्तम् इति चेत् धर्मिग्राहकप्रमाणसिद्धत्वं द्योतयितुम्। इमानि इत्यनेन किमुच्यते? कश्चित् निर्देशः प्रतिपाद्यते। इमानि इति कथनेन प्रमाणसिद्धत्वं ज्ञायते। धर्मिग्राहकप्रमाणं तत्र वर्तते इति। भूतशब्देन चेतनाचेतनप्रपञ्चः स्वीक्रियते। प्रपञ्चान्तर्गतः सर्वोऽपि पदार्थः तत्तत् प्रमाणसिद्धः। घटपटादयः प्रत्यक्षप्रमाणसिद्धः। केचित् पदार्थाः शास्त्रैकसिद्धः, केचित् अनुमानेन सिद्धः। एवं वर्तते किल। अत्यन्त अतीन्द्रिये अनुमानं न प्रमाणम् इति भगवताम् आशयः। तद्भवन्तः स्थापयन्तु। नैयायिकादयः ब्रूयुः अत्यन्त अतीन्द्रियं वस्तु अनुमानेन सिद्ध्यति। भाष्यकारेषु तथा न स्वीक्रियते। भवतु तेन प्रमाणेन पदार्थाः सिद्ध्यन्ति। तत् सूचयितुमेव इमानि इत्युक्तम्। किञ्च भूतशब्दः सर्वभूतहिते रतः इत्यादौ अचिन्मिश्र चेतनमात्र परः दृष्टः। श्रीविष्णुपुराण व्याख्यानकाले भूतयोनयः भूतशब्दः श्रीविष्णुपुराणे प्रयुक्तः वर्तते। तत्र अन्यत्रापि गीतायां च प्रयुक्तः वर्तते। तत्र भूतशब्दस्य अस्माभिः अचिन्मिश्र चेतनपर्यन्तम् अर्थः इत्युक्तम्। तत्र विष्णुपुराण व्याख्यानकाले देव मनुष्य तद्यत् स्थावररूप चतुर्विध भेद आश्रय भूतपरत्वमेव इष्टमस्ति। तावन्मात्रं न ग्राह्यम्।
अत्र भूतशब्देन समस्तोऽपि कार्यवर्गः ग्राह्यः इति प्रतिपादयितुम् इमानि प्रमाणसिद्धानि सर्वाणि भूतानि ग्राह्यानि। अत्र कश्चित् प्रश्नः यतो वा इमानि भूतानि इत्यत्र इमानि इत्यस्य विवक्षा न कर्तव्या। ग्रहैकत्वाधिकरणे उद्देश्यविषयणस्य अविवक्षा उक्ता किल इति कश्चित् प्रश्नः। समाधानं वदति ग्रहैकत्वाधिकरणे उद्देश्य विषयणत्वमात्रेण विवक्षा भावः नोक्तः। इदं तु नूतनतया उच्यते। ग्रहैकत्वाधिकरणे उद्देश्य विषयणत्वमात्रेण विवक्षा नास्ति इति वक्तुं न शक्यते। किन्तु अनुवादस्य मूलभूत प्रापक वाक्योक्त अर्थ विरुद्ध विशेषणैः तात्पर्याभावः। अत्र किं भवति, उत्पत्तिवाक्ये बहवः ग्रहाः उत्पन्नाः, तद्विरुद्धतया एकत्वम् अत्र योज्यते चेत् तस्य विवक्षा न कर्तव्या इति। मया पूर्वमुक्तम् अरुणाधिकरण सरणिविवरण्याम् उद्देश्यविषयणम् अविवक्षितम् इति विषये महान् विचारः कृतः, सम्यक् निरूपणं च विहितं वर्तते पूर्वमीमांसारीत्या। तद् अवश्यमस्माभिः द्रष्टव्यम्। इयं श्रुतप्रकाशिका पङ्क्तिरपि अत्र योजनीया, परस्पर ऐक्यकण्ठ्यं सम्पादनीया। तत्र प्रापकवाक्यम् यदस्ति तद्विरुद्धतया यदि एकत्वम् अत्र आगच्छति तर्हि तस्य अविवक्षा क्रियते इत्युक्तम्। अत्र इमानि इति तादृशं नास्ति। अन्यथा अष्टवर्षं ब्राह्मण उपनीयते इत्यत्रापि अष्टवर्षत्वादिविषयेण तात्पर्याभावः इति उच्यताम्। तर्हि उद्देश्यविषयणत्वात् अष्टवर्षत्वं यदि न विवक्ष्यते तर्हि 25तमेऽपि वर्षे ब्रह्म उपनयनं क्रियेत, ज्ञातं वा? अस्य अचिन्त्य विविध विचित्र रचनस्य नियत देशके देशकाल भोग फलभोग ब्रह्मादि स्तंभ पर्यंत क्षेत्रज्ञ मिश्रस्य जगतः इतः कार्यत्वं चेतनस्यापि वक्तव्यम्। धर्मभूतज्ञानद्वारा संकोच विकासो भवतः धर्मभूतज्ञानस्य अचिन्त्य विविध विचित्र रचनस्य नियत देशकाल फलभोग ब्रह्मादि स्तंभ पर्यंत क्षेत्रज्ञ मिश्रस्य। अत्र कश्चित् अंशः ग्रहैकत्वादिकरणविषये श्रुतप्रकाशिकायां यद्यपि एवम् उक्तमस्ति, तत्रैव यद्वा इति पक्षान्तरम् उक्तम्। प्रापकवाक्येषु जगद्वैचित्र्यं स्पष्टमस्ति इति कृत्वा इमानि इत्यत्र इदमर्थः ग्राह्य एव इति समाहितम्। ततः परं यद्वा इति पक्षान्तरम् उक्तम्। यत्र प्रयुक्तस्य शब्दस्य अर्थ अविवक्षायाम् अन्वयानुपत्या अनर्थक्यं भवति तत्र उद्देश्यविषयेण विवक्षा तत्र तत्र अङ्गीकृता इति। प्रयुक्तस्य शब्दस्य अर्थ अविवक्षा यदि क्रियते तदानीम् अन्वयानुपत्या अनर्थक्यं भवति।
अनर्थक्यं भवति तत्र उद्देश्य विषयेण विवक्षा कर्तव्या किमर्थं यद्वा पक्षः मीमांसकैः पूर्वोक्तपक्षः नादृतः कदाचित् आरोपः क्रियेत श्रुतप्रकाशिकाचार्य मीमांसा अज्ञानेन किमपि लिखितम् इति श्रुतप्रकाशिकाचार्य प्रथमतः एवं पक्षः लिखितः अनन्तरं यद्वा इति पक्षान्तरम् इमानि इत्यस्य अन्वयः यदि नोचेत् तर्हि अनर्थक्यं भवति जगद्वैचित्र्यप्रापकम् इदम् इमानि इति पदम् तद् यदि त्यज्यते देवादिस्थावरपर्यन्तस्य भूतजातस्य सृष्टिस्थित्यादिकम् उच्यते चेत् किं प्रयोजनं तेन किं प्रयोजनमस्ति वा तद् ब्रह्मलक्षणं भवति वा तादृशं ब्रह्म अस्मिन् शास्त्रे प्रतिपिपादयितं वा नास्ति किल अतः तत्र विवक्षा कर्तव्या तस्य उदाहरणं ग्रहेकत्वाधिकरण अनन्तराधिकरणं किञ्चिदस्ति एकत्वं न विवक्षते किल ग्रहत्वमपि न विवक्षणीयं वा इति पृष्ट्वा ग्रहत्वस्य विवक्षायाः अभावे अन्वयबोधेव न भवति तदा ग्रहत्वस्य विवक्षा कर्तव्या तदपि अत्र लिखितमस्ति अनन्तरं अग्निन आदधीत इत्यत्र तृत्वस्य विवक्षा क्रियते अग्निन आदधीत इत्यत्र तृत्वस्य विवक्षा क्रियते इदपि एकम् उदाहरणम् एकस्य अग्नेः आधानं वा त्रेताग्नेः आधानम् अन्यदपि उदाहरणमेकमस्ति तद्भवन्तः स्थापयन्तु मया उक्तमिति मन्ये यस्योभयगं हविराष्टिमाच्छति ऐन्द्रं पञ्चशरावम् ओदनं निरूपयेत् इति वाक्यम् यस्योभयगं हविराष्टिमाच्छति ऐन्द्रं पञ्चशरावम् ओदनं निरूपयेत् इति श्रुतिवाक्यम् अच्छित्रे वर्तते यस्य पुरुषस्य उभयं हविः आर्तिम् आर्च्छति नाम आर्तिं प्राप्नोति नश्यति इत्यर्थः उभय हविरार्तिः यदि भवति तस्मिन् निमित्ते किं कर्तव्यम् ऐन्द्रं पञ्चशरावम् ओदनं निरूपयेत् इति नैमित्तिकी इष्टिः काचित् उक्ता तत्र पृष्टम् उभय हविरार्तिः इत्युक्तं किल उभय हविरार्तित्वम् इत्यत्र आर्तिशब्दः नाशकः नाशत्वम् एव उद्देश्यविषयणं भवति अविप्रतियोगिकत्वं कुतः उभयः विप्रतियोगिकत्वं कुतः इति पृष्टम् उद्देश्यविषयेण अविवक्षितं किल एकत्ववत् इति पृष्ट्वा तत्र कश्चन निर्णयः कृतः यावता उद्देश्यसिद्धिः न भवति निमित्तमपि उद्देश्यमेव उद्देश्यं द्विविधम् ईप्सित उद्देश्यम् अनीप्सित उद्देश्यं चेति स्वर्गादिकम् ईप्सितम् उद्देश्यम् निमित्तं तावत् अनीप्सितम् उद्देश्यम् राहुपरागादिकम् तर्हि यावता विशेषणेन वस्तुसिद्धिर्न भवति तावत् विशेषणं विवक्षितमेव अतः तत्र अविरार्तित्वम् उद्देशितावच्छेदकम् अथवा उभयार्तित्वम् उद्देशितावच्छेदकमिति पक्षद्वयमपि खण्डदेवेन उक्तमस्ति अस्तु तदपि अत्र योजयितुं शक्यते अन्यदपि वक्तुं शक्यते उदाहरणम् विशिष्टाम् आर्थिभावनाम् उद्दिश्य शाब्दीभावना विधीयते इति नवीनपक्षः प्राचीनपक्षे शाब्दीभावनाम् उद्दिश्य अर्थीभावना विधीयते भावना शाब्दबोधे मुख्य विशेष्यभूता मीमांसकमते शाब्दीभावना वा अर्थीभावना प्राचीनमते शाब्दीभावना प्रायः नवीनैः अर्थीभावना उच्यते अस्तु अर्थीभावना उद्देश्यभूता इत्युक्तौ शाब्दीभावना अर्थीभावना एव अन्वेति शाब्दीभावना नाम प्रवर्तनम् विशिष्टा अर्थी शाब्दीभावना अर्थीभावनां प्रति अन्वेति विशिष्ट अर्थीभावना विषयः विशिष्ट अर्थीभावना शाब्दीभावना विषयः इत्युच्यते एवं खलु उच्यते तत्र उद्देश्यं भवति अर्थीभावना अंशत्रये विशिष्ट अर्थीभावना उद्देश्य विशेषस्य अविवक्षा क्रियते वा खण्डदेवेन पृष्टमस्ति
विशेषस्य अविवक्षा क्रियते चेत् आर्ति भावनायाः स्वरूपमेव न भविष्यति। भावनायाः स्वरूपम् अंशत्रये वैशिष्ट्ये एव। एतत् सर्वम् अस्माभिः स्थापनीयं। यद्वा इति पक्षे इदं सर्वम् इष्टमस्ति। यतः प्रथमपक्षः समीचीनः एव, परन्तु मीमांसकैः तथा न व्याख्यातं। तर्हि तु अन्ये वदेयुः एतादृशरीत्या किमर्थं व्याख्यानं कृतमस्ति शुद्धप्रकाशिकायां। यतः यस्मात् सर्वेश्वरात् निखिलेय प्रत्यनेकस्वरूपात् सत्यसङ्कल्पात् ज्ञानानन्दात् अनन्तकल्याणगुणात् सर्वज्ञात् सर्वशक्तेः परमकारुणिकात् परस्मात् पुंसा सृष्टिस्थितिप्रलयाः प्रवर्तन्ते तद्ब्रह्मेति सूत्रार्थः इति। यतः इत्यस्ति किल, यतः इत्यत्र तसि प्रत्ययः सार्वविभक्तिक तसिः इत्युच्यते। सार्वविभक्तिकः तसिः श्रुतौ येन यतः यत् यत् प्रयन्ति अभिसंविशन्ति यत् द्वितीया विभक्ति एवं विभक्तित्रयं वर्तते इति कृत्वा तदनुसारेण सूत्रे यतः इत्यस्य सार्वविभक्तिकत्वं स्वीकर्तव्यम्। अत्र सार्वविभक्तिकः तसिः प्रत्ययः बोध्यः। श्लोकार्थः ज्ञातव्यः। श्रुत्यर्थः यतः वा इमानि भूतानि जायन्ते यच्छब्दः वर्तते। वा इति शब्दः वर्तते। शब्दद्वयमपि प्रसिद्धिद्योतकः। यच्छब्दः पूर्वप्रसिद्धे विषये वर्तते। यः जानक्याः पाणिं गृहीतवान् सः मम सर्वथा नमस्यः इति कश्चित् वदति इति मन्यताम्। जानकी पाणिग्रहणं भगवता रामेण कृतमिति वयं सर्वे जानीमः इत्यर्थः। तथा ज्ञायते चेदेव यः जानकी पाणिग्रहणं कृतवान् सः मम अत्यन्तं नमस्यः इति वक्तुं शक्यते। यच्छब्दयोगप्राथम्यम् यद्वृत्तयोगप्राथम्यम् इत्यादि उद्देश्य लक्षणम् तद्वृत्तमेवकारश्च स्यादुपादेय लक्षणम् इति कुमारलवार्तिकम्। यद्वृत्तयोगः प्राथम्यम् यच्छब्दयोगः प्रथमतः निर्देशश्च उद्देशलक्षणम्। अत्र यतो वा इमानि भूतानि जायन्ते यतः इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति सन्ति अभिसंविशन्ति। यत् प्रयन्ति इति तिङन्तशब्दः नास्ति, शत्रन्तशब्दः। यत् वस्तु प्रयन्ति सन्ति अभिसंविशन्ति तत्र प्राप्तानि सन्ति अभिसंविशन्ति प्रलयं यान्ति तद्विजिज्ञासस्व तद्ब्रह्मेति इति। अत्र जन्म स्थिति लय कारणत्वं भगवतः प्रतिपाद्यते। त्रीणि लक्षणानि इति एकः पक्षः। तृतीयं मिलित्वा एकं लक्षणमिति अपरः पक्षः। त्रीणि पृथक् लक्षणानि इति पक्षे स्वारस्यमधिकम्। त्रीणि एकं लक्षणमिति वदताम् अभिप्रायः फलमपि च तदा शङ्कितार्थविदासः इति अधिकरणसारावल्याम् उक्तम्। तर्हि त्रीणि लक्षणानि किमर्थं नोच्यन्ते इति त्रीणि लक्षणानि अनुक्त्वा एकं लक्षणम् इति नोच्यते तर्हि किमायाति सृष्टिकारणम् अन्यत् लयकारणम् अन्यत् इति शङ्का स्यात्। अतः त्रीणि मिलित्वा एकं लक्षणम् इति पक्षः।
तर्हि पुनः शङ्का सृष्टिकारणत्वं भगवत्येव वर्तते, लयकारणत्वमपि भगवत्येव वर्तते, तर्हि का शङ्का भवति? शङ्का या कापि भवितुमर्हति। सर्वसृष्टिकारणत्वं तु भगवत एव असाधारणधर्मः, सर्वलयकारणत्वं भगवत एव असाधारणधर्मः, तथा सर्वस्थितिकारणत्वमपि। तर्हि का शङ्का भवितुमर्हति? अतिव्याप्तिवारकत्वम् एकैकस्य कारणत्वस्य तत्र शुद्धत्वे अन्यानि अनपेक्षितानि इति प्रश्नः, अन्यानि अनपेक्षितानि इति प्रश्नः। तत्र उच्यते तथा नास्ति, त्रीणि पृथक् कारणानि इति कथनापेक्षया त्रीणि मिलित्वा कारणमित्युक्तौ तत्र तेषां परस्परं भेदशङ्का भवति, भेदशङ्का विदासः भविष्यति। मिलित्वा कारणमित्युक्तौ भेदशङ्का विदासः भवति इति केचित् इदं न स्वीकुर्वन्ति। कुतः? शास्त्रं लक्षणपरं, लक्षणग्रन्थस्तावत् एतादृशशङ्कानिरासार्थः कदापि न भवति। एतादृशशङ्का भविष्यति, शङ्कावारणार्थं लक्षणैदं दृढम् इति कथनम् अन्वारक्ष्यवादः। अतिव्याप्ति अव्याप्ति असम्भवनिरासार्थं हि दलानि भवेयुः, ज्ञातं वा इति विपक्षः। एवञ्च त्रीणि लक्षणानि इति पक्षोऽपि वर्तते, मिलितं लक्षणम् इति पक्षोऽपि वर्तते। अन्ये तु आचार्याः एवं वदन्ति, त्रीणि लक्षणानि इति मास्तु, इति पक्षः मास्तु, मिलितं लक्षणमेव। किं प्रयोजनं चेत् भगवतः कश्चित् उत्कर्षविशेषत्वेन प्रदर्श्यते। एकैकस्य लक्षणस्य साधुत्वेपि त्रीणि लक्षणानि कथ्यन्ते चेत् तेन किं भवति? कश्चित् उत्कर्षविशेषः, निरतिशयः उत्कर्षः कश्चित् लभ्यते। सृष्टिकारणत्वम् अन्यत्र असम्भवी, सकलस्थितिकारणत्वम् अन्यत्र असम्भवी, अलम्। तथापि कारणत्वं मिलितं यदि लक्षणम् उच्यते तर्हि परमत्वं लभ्यते, साक्षादेव लभ्यते इति अन्येषाम् आशयः। एवञ्च पक्षद्वयमपि वर्तते सिद्धान्ते। सर्वज्ञात् सर्वशक्तेः परमकारुणिकात् परस्मात् पुंसः सृष्टिस्थितिप्रलयाः प्रवर्तन्ते तद्ब्रह्मेति सूत्रार्थः। अथ किञ्चित् पश्यन्तु, स्वारस्यं बहूनि दलानि भाष्यकारेण उक्तानि। एतानि दलानि केवलं भगवदनुभवार्थं न, मया पूर्वमेव उक्तं। भाष्यग्रन्थे बहुवारं बहूनि विशेषणानि भगवतः दीयन्ते भगवता भाष्यकारेण। तद्रुतेन कारणेन तद्व्याजेन भगवान् अनुभवति परमात्मानं इति एकं समाधानं। न केवलं तत् एकैकस्यापि पदस्य सार्थक्यमस्ति, अस्माभिः तद्रीत्यापि चिन्तनीयं, तस्य सार्थक्यमस्ति। तत्र तावत् ब्रह्मणः निरतिशयबृहत्वं वक्तव्यं। निरतिशयबृहत्वप्रतिपादन औपैरिकानि एतानि विशेषणानि इति अस्माभिः वक्तव्यम्। इतः परं विषयवाक्यम् उच्यते, विषयो विषयश्चैव पूर्वपक्षः तथोत्तरं निर्णयश्चेति पञ्चाङ्गं प्राञ्चोऽधिकरणं विदुः बहवः पाठाः सन्ति। विषयो नाम संशयः, पूर्वपक्षः, तथा उत्तरं निर्णयः इति तत्र पञ्च अङ्गानि अत्र उच्यन्ते।
भृगुर्वैवारुणैः वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति। भगवः हे भगवन् अधीहि ब्रह्म अधीहि ब्रह्म पद इत्यारभ्य यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति इति श्रूयते। तत्र संशयः किम् अस्माद् वाक्यात् ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते न वा? अस्माद् वाक्यात् ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते वा? इदमपि अहं वदामि। अत्र प्रसङ्गात् सूत्रार्थवर्णनकाले ब्रह्म लक्षणतः प्रतिपत्तुं शक्यते इति निर्दिश्यते वा? ब्रह्मपक्षक अनुमानं विवक्षितं वा शास्त्रपक्षक अनुमानं विवक्षितं वा इति चेत् ब्रह्मपक्षक अनुमानमेव चतुर्षु अधिकरणेषु उच्यते प्रायः सर्वैरपि। परन्तु दीपे भगवता स्वयं शास्त्रपक्षकतया समन्वयः कृत्वा स्थापितः वर्तते। किं प्राप्तं न शक्यमिति ब्रह्मलक्षणतः प्रतिपत्तुं न शक्यम्। भेदः नास्ति उभयमपि युक्तमित्येव वक्तव्यम्। तत्र दीपे यद्यदुक्तं तत्सर्वं भाष्ये तथैव वक्तव्यमिति निर्बन्धो नास्ति। भाष्ये उक्तमपि स्वयं दीपे अन्यथा उक्तं वर्तते भगवता। अन्यथा उक्तम् एकम् उदाहरणं वदामि। तदुपरि अपि बादरायण सम्भवात् इति सूत्रमस्ति। तत् उपरि वर्तमानानां देवादीनामपि तत् ब्रह्मोपासनं सम्भवति। एवं भगवान् बादरायणः आचार्यः मन्यते। सम्भवात् अर्थित्व सामर्थ्ययोः देवानामपि सम्भवात् इति अर्थः भाष्यरीत्या। दीपे तदुपरि मनुष्योपरि वर्तमानानामपि इति व्याख्यानं कृतमस्ति। किं कुर्मः? ईक्षतेर्नाशत्वम् इत्यत्र ईक्षतेर्धातोः श्रवणादिति भाष्यम्। दीपे ईक्षणात् इत्युक्तम्। आपाततः वयं पश्यामश्चेत् ईक्षते स्थिपा निर्देशः शब्दपरत्वं। शब्दः हेतुर्न भवति किल, ईक्षणं हि हेतुर्भवति। अतः स्वयं भगवता ईक्षणादि इत्युक्तं दीपे इति वक्तुं शक्यते। परन्तु तत्र वैशिष्ट्यमस्ति। ईक्षणादित्युक्तौ ईक्षते इत्यस्य यत् प्रयोजनं न भविष्यति इति केन उच्यते? श्रुतप्रकाशिकायाम् उच्यते आचार्यैः। तद् तैः उच्यते यद् अर्थतः लब्धं तत् ईक्षणादित्युक्तम्। ईक्षतेर्धातोः श्रवणादित्यस्य श्रूयमाणाद् ईक्षति धातोरित्यर्थः। तेन तत्र अन्यार्थवर्णनं कर्तुं न शक्यते इत्यादिकं तत्र विवृतं वर्तते श्रुतप्रकाशिकायां। तत्र फलं लिखितं वर्तते श्रूयमाणाद् ईक्षति धातोः इति व्याख्यानम्। अतः भाष्ये यदस्ति तत् दीपे नास्ति चेत् दीपे वर्तमानं सर्वथा भाष्यविरुद्धम् इति अभिप्रायः न। भाष्ये यदुक्तं तदेव अस्माभिः ग्राह्यम्। दीपे उक्तं तु भाष्यानुसारेण योजनीयम्। दीपस्य कर्ता तु अन्यः नास्ति किल, न शक्यम् इति। यतावत् धर्मादयः विशेषणत्वेन ब्रह्मलक्षयन्ति। अत्र फलफलिभावः श्रुतप्रकाशिकायां लिखितः वर्तते। एवं कस्य सम्प्रदायः वर्तते फलफलिभावस्य पठनम् इति। फलफलिभावः यदि कण्ठस्थीकर्यते तर्हि बहु उपयोगः भवति इति प्राचीनानाम् अभिप्रायः।
न शक्यमिति न तावज्जन्मादयः विशेषणत्वेन ब्रह्मलक्षणमिति ब्रह्म लक्षणं जन्मादिकं जन्मादिकं विशेषणत्वेन लक्षणं वा उपलक्षणत्वेन लक्षणं विशेषणत्वपक्षः खण्ड्यते अनेक विशेषण व्यावृत्तत्वेन ब्रह्मणः अनेकत्व प्रसक्ते अनेक विशेषणैः व्यावर्तनं क्रियते चेत् ब्रह्म अनेकं स्यात् जन्म विशिष्टं ब्रह्म कारणता संबंधेन जन्म विशिष्टं ब्रह्म कारणता संबंधेन स्थिति विशिष्टं ब्रह्मणा भिन्नम् एतेव विशेषण भेदेन सर्वभेदः भविष्यति विशेषणानां व्यावर्तकत्वं स्वभावः विशेषणत्वं हि व्यावर्तकत्वं तत्र पृच्छति देवदत्तश्यामो युवा रोहिताक्षः समपरिमाणः इत्यत्र विशेषणबहुत्वेपि एक एव देवदत्तः प्रतीयते वो देवदत्तः श्यामो युवा लोहिताक्षः समपरिमाणः इत्यत्र विशेषणबहुत्वमस्ति तथापि देवदत्तभेदः नास्ति खलु विशेषणानाम् आश्रयभेदकत्वमिति नियमः नास्ति किल इति प्रश्नः समपरिमाणः इति शब्दस्य अर्थः मया उक्तः स्मर्यते वा केनापि समपरिमाणः इति शब्दस्य अर्थः सर्वे अवयवाः अद्भुतव्याख्यानः सर्वे अवयवाः समानाः यावत् दीर्घः भवति हस्तात् तावान् दीर्घः पादः तावती दीर्घा भवति नासिका इति वा उपमानं सम्यक् अस्ति मया शब्दः उचितपरिमाणः इत्यर्थः समपरिमाणः इत्यस्य उचितपरिमाणः इत्यर्थः समपरिमाणः एवमस्ति इत्यर्थः तथा नास्ति उचितपरिमाणः अवयवाः इदानीं तत्र पादः दीर्घः भवति हस्तः ह्रस्वः भवति चेत् औचित्यं न भवति नासिका बहु अल्पा भवति तत्र मुखं तु व्याघ्र सिंहसदृशं भवति चेत् तदानीमपि औचित्यं न भवति उचितपरिमाणः इत्यर्थः अत्र पश्यन्तु विशेषणबहुत्वम् अस्ति चेदपि देवदत्तः एक एव प्रतीयते चेत् तत्र वदति तेन किं जन्मकारणत्वं स्थितिकारणत्वं लयकारणत्वम् इति विशेषणबहुत्वम् अस्ति चेदपि देवदत्तः एकः यथा तत्र तद्वत् ब्रह्म एकमेव भवतु इति पृष्टम् नैवं तत्र प्रमाणान्तरेण ऐक्यप्रतीतेः एकस्मिन्नेव विशेषणानाम् उपसंहारः तत्र प्रमाणान्तरेण प्रत्यक्षादिना देवदत्तस्य एकत्वं प्रतीतम् अतः विशेषणानाम् आश्रय व्यावर्तकत्वम् इति यः स्वभावः सः तत्र व्याहतः विशेषणानाम् आश्रय व्यावर्तकत्वम् इति स्वभावः स स्वभावः तत्र तु गतः कुतः गतः विशेषणानाम् व्यावर्तकत्व स्वभावः विशेषणानाम् व्यावर्तकत्व स्वभावः तत्र नास्ति प्रतिहतः प्रमाणान्तरेण आश्रयस्य एकत्वं प्रतीतं यतः अत्र तु अनेनैव विशेषणेन ब्रह्म लिलक्षयिषितम् ब्रह्म तु प्रमाणान्तरेण न ज्ञातम् एतद् विशेषणेनैव लक्षणेनैव ब्रह्म ज्ञातव्यं वर्तते एवञ्च स्वतः विशेषणानां यद् आश्रय व्यावर्तकत्वम् इति धर्मः तथैव तिष्ठति विशेषणानाम् आश्रय व्यावर्तकत्वम् इति स्वभावसिद्धः धर्मः स धर्मः
स धर्म तथैव तिष्ठति। ब्रह्मणः प्रमाणान्तरेण ऐक्यम् अनवगतमिति व्यावर्तकभेदेन ब्रह्मभौत्वम् अवर्जनीयम्। सः पृच्छति ब्रह्मशब्द ऐक्यात् अत्रापि ऐक्यं प्रतीयते इति सिद्धान्ति। ब्रह्मशब्दः अत्र एकप्रयुक्तः इति नार्थः। ब्रह्मशब्द ऐक्यादित्यस्य एकवचनान्ततया ब्रह्मशब्दस्य प्रयोगादित्यर्थः। एकवचनान्ततया ब्रह्मशब्दस्य प्रयोगात् अत्रापि ऐक्यं प्रतीयते। अत्रापि ऐक्यं प्रतीयते इति चेत् न अज्ञातगोव्यक्तेः जिज्ञासो पुरुषस्य खण्डो मुण्डः पूर्णशृङ्गो गौरित्युक्ते गोपदैक्येऽपि खण्डत्वादिव्यावर्तकभेदेन गोव्यक्तिबहुत्व प्रतीतेः ब्रह्मव्यक्तयो अपि वक्ष्यस्युः। पश्यतु, गोव्यक्तिं धर्मस्वरूपा कश्चित् न जानाति। खण्डो मुण्डः पूर्णशृङ्गो गौः इति प्रयुज्यते। एकवचनान्तगो शब्दः वर्तते। तदानीमपि गौः ऐक्यं प्रतीयते वा? ब्रह्म न जानाति पुरुषः, गोव्यक्तिं न जानाति पुरुषः दृष्टान्ते। तत्रापि एकवचनम् अस्ति, अत्रापि एकवचनम् अस्ति। खण्डो मुण्डः पूर्णशृङ्गाः गौरित्यत्र एकवचनान्तधर्मिपदप्रयोगे सत्यपि व्यक्तिभेदः प्रतीयते। न हि खण्डो गौः मुण्डो भवितुमर्हति, मुण्डो गौः पूर्णशृङ्गो भवितुमर्हति। ज्ञायते वा? खण्डो नाम खण्डितशृङ्गकः, मुण्डो नाम सर्वात्मना त्यक्त शृङ्गकः, पूर्णशृङ्गः नाम पुष्कलशृङ्गकः। तत्र उच्यते ब्रह्मशब्दस्य एकवचनान्तप्रयोगः अस्ति चेदपि विशेषणभेदे सति आश्रयभेदः अवर्जनीयः एव। अतः जन्म स्थित्यादि कारणत्वानां विशेषणत्वेन लक्षणत्वं न भवितुम् अर्हति। युगपत् तत्र कारणत्वं न सम्भवति इति पूर्वमेव ज्ञातम्। स कश्चित् दोषः वर्तते। सः अंशः अत्र भाष्ये स्पष्टं नोक्तः। युगपत् सृष्टिस्थितिलय कारणत्वं कथं सम्भवति इत्यपि प्रश्नः कश्चित् वर्तते। अत एव लिलक्षयिषिते वस्तुनि येषां विशेषणानां सम्भूय लक्षणत्वमपि अनुपन्नम्। येषां पृथक् लक्षणत्वमपि नास्ति, विशेषणत्वेन येषां सम्भूय लक्षणत्वमपि नास्ति इति उच्यते। सृष्टिस्थितिप्रलयाः प्रत्येकलक्षणानि वा भवन्तु, सम्भूय लक्षणानि वा भवन्तु, पक्षद्वयेपि विशेषणत्वपक्षे आश्रिते आश्रयभेदकत्वम् अवर्जनीयम् इत्युच्यते। ज्ञातं वा? नापि उपलक्षणत्वेन लक्षयन्ति आकारान्तर अप्रतिपत्तेः। अतएव इत्युक्ते विशेषणानां व्यावर्तकत्वात् एवं विशेषणभेदस्य स्वतः विशेष्यभेदहेतुत्वादिकः। तत् सम्भूय लक्षणत्वपक्षे तत्र पृथक् लक्षणत्वपक्षे च समानं। पृथक् लक्षणत्वपक्षेऽपि त्रीणि विशेषणानि किल, एकस्मिन्नेव त्रीणि विशेषणानि किल। त्रयाणां विशेषणानाम् आश्रयभेदकत्वसम्भवात् तत्र त्रीणि ब्रह्माणि स्युः तत्पक्षे। नापि उपलक्षणत्वेन लक्षयन्ति
आकारांतर अप्रतिपत्ते उपलक्षणत्व पक्षः खण्ड्यते। आकारांतर अप्रतिपत्ते इत्युच्यते। तत्र उपलक्षणस्थले एकः उपलक्षणाकारः अपरः पूर्वप्रतिपन्नाकारः अन्यः भवति उपलक्ष्याकारः। यत्र अयं सारसः स देवदत्तकेदारः इत्यत्र केदारत्वं पूर्वप्रतिपन्नाकारः, सारस संबंधः उपलक्षणाकारः, उपलक्ष्याकारः देवदत्तकेदारत्वं। देवदत्तकेदारः इति तेन न ज्ञायते किल पूर्वं। देवदत्तकेदारत्वम् उपलक्ष्याकारः, केदारत्वं तावत् पूर्वप्रतिपन्नाकारः। तद्वत् अत्र आकारान्तरप्रतिपत्तिः नास्ति। आकारत्रयं नास्ति इत्युच्यते। शाखायां चन्द्रः इत्युच्यते। शाखा चन्द्रविषये उपलक्षणम् इत्युच्यते। तत्रापि देशविशेषसम्बन्धः उपलक्ष्याकारः, शाखा अथवा शाखाग्रम् उपलक्षणम्। शाखाचन्द्रयोश्च ऋजुप्रदेशवर्तित्वं सम्बन्धः, ऋजुप्रदेशवर्तित्वं सम्बन्धः स च वाक्यावगतः वर्तते। तत्र आदित्यादिव्यावर्तकं चन्द्रशब्दबोध्यं चन्द्रसंस्थानं तृतीयाकारः इत्युच्यते। तत्र पश्यन्तु, उपलक्ष्याकारः कालविशेषे देशविशेषसम्बन्धः उपलक्ष्याकारः। उपलक्षणं शाखाग्रम्। पूर्वप्रतिपन्नाकारः कः? पूर्वप्रतिपन्नाकारः तत्र चन्द्रशब्दबोध्यत्वम् इत्यस्ति किल। चन्द्रशब्दबोध्यत्वं पूर्वप्रतिपन्नाकारः। उपलक्षणानाम् एकेन आकारेण प्रतिपन्नस्य केनचित् आकारान्तरेण प्रतिपत्ति हेतुत्वं हि दृष्टम्। यत्र अयं सारसः स देवदत्तकेदारः इति इत्यादिषु ननु च सत्यं ज्ञानवान्तं ब्रह्म इति प्रतिपन्नाकारस्य जगज्जन्मादीनि उपलक्षणानि भवन्ति। अत्र प्रश्नः कृतः, आकारान्तर अप्रतिपत्तिः इत्युच्यते। आकारान्तर शब्देन किम् उच्यते? पूर्वप्रतिपन्नाकारः नास्ति इत्युच्यते। आकारान्तर अप्रतिपत्तिरूपः दोषः इत्युच्यते किल। आकारान्तर अप्रतिपत्तिशब्देन किम् उच्यते? पूर्वप्रतिपन्न आकारः नास्ति इत्युच्यते प्रकृते। तत्र पृच्छति पूर्वपक्षी, सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यमस्ति। तेन प्रतिपन्न आकारः, तेन प्रतिपन्नः कश्चित् आकारः, तादृश आकारविशिष्टस्य ब्रह्मणः इति प्रतिपन्नाकारस्य बहुव्रीहिसमासः, प्रतिपन्नाकारस्य वस्तुनः जगज्जन्मादीनि उपलक्षणानि भवन्ति इति। तत्र उच्यते अन्योन्याश्रयः इति। अत्र अन्योन्याश्रयः भवति, आत्माश्रयः च भवति। कथम्? इतरेतरप्रतिपन्नाकारापेक्षत्वेन उभयोः लक्षणवाक्ययोः अन्योन्याश्रयणात् इति। कथम्? अत्र श्रुतप्रकाशिका द्रष्टव्या। तत्र अनवस्थापि उच्यते, आत्माश्रयोऽपि उच्यते, अन्योन्याश्रयोऽपि उच्यते, अन्योन्याश्रयोऽपि उच्यते। कथम् चेत् सत्यत्वादयः विशेषणतया लक्षणानि वा उपलक्षणतया लक्षणानि वा। विशेषणतया
सत्यत्वादयः लक्षणानि इति वक्तुं न शक्यते। सत्यत्वादयः विशेषतया लक्षणानि इति वक्तुं न शक्यते। सत्यत्वादीनां विशेषणतया लक्षणत्वं नास्ति। यतः विशेषणानां व्यावर्तकत्वस्वभावात् पूर्वोक्तदोषः भविष्यति। सत्यत्वादीनाम् उपलक्षणतया व्यावर्तकत्वम् इति स्वीक्रियते तर्हि आकारान्तरप्रतिपत्तिः अपेक्ष्यते। वाक्यान्तरेण प्रतिपत्तिः यदि उच्यते तर्हि अनवस्था। पूर्वप्रतिपन्न आकारस्य प्रतिपत्त्यर्थं यतो वा इति वाक्यं सत्यादिवाक्यम् अपेक्षते। सत्यादिवाक्यं वाक्यान्तरम् अपेक्षते चेत् अनवस्था भवति। स्वेनैव ज्ञायते इति चेत् आत्माश्रयः। यतो वा इमानि भूतानि इति वाक्येन पूर्वप्रतिपन्नाकारः लभ्यते इति चेत् अन्योन्याश्रयः। यतो वा इति वाक्येन लब्धं पूर्वप्रतिपन्नाकारम् अपेक्ष्य सत्यादिवाक्यम् उपलक्ष्याकारमिति समर्पयेत् तर्हि सत्यादिवाक्येन लब्धं पूर्वप्रतिपन्नाकारम् अपेक्ष्य यतो वा इमानि भूतानि इति वाक्यं तत्र उपलक्ष्याकारं समर्पयति इति कृत्वा अन्योन्याश्रयः भवति। अतः लक्षणतः ब्रह्म प्रतिपत्तुं शक्यते इति। अतः न लक्षणतः ब्रह्म प्रतिपत्तुं शक्यते इति स्थितिः। एवं सत्यत्वादयः विशेषणतया लक्षणभूताः सत्यपूर्वमेव दोषः भवति। शास्त्रे यत्र कुत्रापि एकत्वेन विशेषणेन ब्रह्म न उच्यते। सत्यं ब्रह्म इति कुत्रापि न। प्रज्ञानं ब्रह्म, आनंदो ब्रह्म, आनंदो ब्रह्म इति वेदानादित्यस्ति, प्रज्ञानं ब्रह्म इत्यस्ति। अस्तु, तेन किम् अस्ति? तदेव विशेषणम्। इदानीम् एकमेव विशेषणम् अस्ति इति कृत्वा विशेषस्य ऐक्यमेव सिद्ध्यति। तदेव पूर्वप्रतिपन्नाकारः इति कृत्वा अस्य इदानीन्तन वाक्यस्य यदपेक्षते पूर्वप्रतिपन्नाकारः तत्र आगच्छति। किन्तु अनेन वाक्येन प्रदर्शितं भवितुमर्हति ब्रह्म इति एवं वक्तुं शक्यते। आनन्दो ब्रह्म इति वाक्यमस्ति। तेन वाक्येन एकविशेषणविशिष्टत्वेन ब्रह्म अवगतम्। तस्य तदेव पूर्वप्रतिपन्नाकारः आनन्दत्वमेव पूर्वप्रतिपन्नाकारः। इदानीं तदेव पूर्वप्रतिपन्नाकारः तेन उपलिखितमर्थे पूर्वप्रतिपन्नाकारः आनन्दत्वं तद्विशिष्टे यतो वा इमानि भूतानि इति वाक्येन उपलक्ष्याकारः समर्प्यते इति वक्तव्यं विशेषणत्वपक्षे। पूर्वं सम्भूय लक्षणत्वे कथं विशेषव्यावर्तकत्वं विशेषभेद अपादकत्वं त्रीणि लक्षणानि चेत् अस्य समाधानं वदामि। आनन्दो ब्रह्म, प्रज्ञानं ब्रह्म, निर्गुणं ब्रह्म, बहूनि वाक्यानि सन्ति। एकविषयेण मात्र बोधकानि। तानि वाक्यानि ब्रह्मलक्षणत्वेन स्वीकर्तुं न शक्यन्ते। लक्षणवाक्यं चेत् तत्र पुष्कलतया इतरव्यावृत्ति तत्र लभ्येत। सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्यं तादृशं। तत् ब्रह्म तथा परिच्छिन्नति। कथं परिच्छिन्नति इति अग्रे वक्ष्यामि। स्वयं भगवता वक्ष्यते। अतः आनन्दो ब्रह्म इति एकविषयेण विशिष्टतया ब्रह्म प्रतिपादकं वाक्यमस्ति एव। तद्वाक्यं तु अत्र स्वीकर्तुं न शक्यते। असाधारणं न भवति।
असाधारणं न भवति परन्तु तत्र कश्चित् प्रश्नः भवति पूर्वप्रतिपन्नाकारस्य प्रतिपादनार्थं किल स्वीक्रियते आनन्दो ब्रह्म इति वाक्यमेव स्वीकुर्मः तत्र एकविषयेण विशिष्ट आनन्दत्वरूप एकविषयेणेन विशिष्टं वस्तु ज्ञायते तस्य तावत् पुष्कलतया अत्र लक्षणम् उच्यते इति वक्तुं शक्यते वाक्यान्तरं पुनः तत्र न परित्यज्यते एकमेव वाक्यं स्वीकृतमिति नास्ति तत्र लिङ्गमानां भवति अपि च एकं वाक्यं गृहीते चेदपि ब्रह्मण इतरविशेषणानि प्रत्येकं विशेषणानि तत्र वाक्यान्तरे प्रतिपाद्यन्ते एव अतः विशेषणानां तत्र भेदकत्वम् इति पक्षे एकं वाक्यं वा बहुविशेषणघटितं वाक्यं वा एकविशेषणमस्ति घटितं वा तत्र विशेषणत्वेन स्वीकर्तुं न शक्यते तथा नास्ति तत्र तु वयं क्रमशः कोटिक्रमेण अस्य प्रश्नस्य समाधानं ब्रूमः एकविषयेण विशिष्टतया ब्रह्म प्रतिपादकं वाक्यम् अस्ति वा न अस्ति तद्वाक्यं स्वीकुर्मः तत्र विषयणस्य इतरव्यावर्तकत्वं नास्ति तेन प्रतिपन्नं तेन धर्मेण विशिष्टतया प्रतिपन्नं तद् ब्रह्म यतो वा इमानि इति वाक्येन लब्धेन उपलक्ष्याकारेण उपलक्षितं भवति इति उच्यते चेत् को दोषः इति प्रश्नः तत्र अस्माभिः वक्तव्यं सत्यं ज्ञानमनन्तं ब्रह्म इति तु पुष्कलतया इतर व्यावृततया ब्रह्म प्रतिपादयति आनन्दो ब्रह्म इत्यादि वाक्यं तादृशं नास्ति किल इति वक्तव्यं तत्र समाधानं वक्तव्यं पूर्वप्रतिपन्नाकारः किल अपेक्षितः पूर्वप्रतिपन्नाकारस्तावत् तत्र लक्षणसदृशः भवेत् इति न निर्बन्धः अतः आनन्दत्वमिति एको धर्मः ज्ञातः तेन धर्मेण विशिष्टे ब्रह्मणि अत्र उपलक्ष्याकारः समर्प्यते इति ब्रूमः इति तत्र समाधानम् एव वक्तव्यं सत्यं तथा वक्तुं शक्यते तावता ब्रह्मबहुत्व वर्जनं ब्रह्मबहुत्वं तु वारयितुं न शक्यते कुतः आनन्दो ब्रह्म इति वाक्यं यथा अस्ति तथा सत्यं ज्ञानवन्तं ब्रह्म इत्यादीनि बहूनि वाक्यानि दृश्यन्ते तानि वाक्यानि यदि वयं परामर्शामः तर्हि बहूनि विशेषणानि लभ्यन्ते विशेषणभेदेन ब्रह्मबहुत्वं तु तावतापि वारयितुं न शक्यते स प्रश्नः तिष्ठत्येव ब्रह्मबहुत्वापत्तिः तिष्ठत्येव तत्र किम् उक्तं श्रुतप्रकाशिकायां पूर्वस्मिन् कल्पे दूषणम् उक्तम् इत्युक्तं किं दूषणं ब्रह्मबहुत्वापत्तिः तद्दूषणं साक्षात् नास्ति चेदपि अन्यद्वाक्यं स्वीक्रियते अस्ति एव अन्यानि वाक्यानि ब्रह्मप्रतिपादकानि वाक्यानि नोपादेयानि इति न निर्बन्धः अन्यानि वाक्यानि ब्रह्मप्रतिपादकानि न उपादेयानि इति निर्बन्धो नास्ति इति भवता एवं पृष्टमस्ति तत्र सम्भूय लक्षणत्वपक्षे कथं व्यावर्तकत्वं ब्रह्मबहुत्वापत्तिः इति अनेकरीत्या भवति विशेषणं चेत् व्यावर्तकं यदि एकं विशेषणं लक्षणम् इति स्वीक्रियते चेत् अन्येन विशेषणेन ब्रह्म लक्षितं भवति चेत् एतद् लक्षणरूपेण विशेषणेन विशिष्टं ब्रह्म तद्ब्रह्मणः भिन्नमिति आयाति एतद् लक्षणरूपं विशेषणम् अन्यलक्षणरूपविशेषणं च मिलित्वा एकं लक्षणम् इति यद्युच्यते तदानीम् अयमेव दोषः विशेषणस्वभावात् आनन्दब्रह्मे तत्र बृहत्वमपि विशेषणं भवति वा तद्विषये चिन्ता इदानीं न तत्र ब्रह्म आनन्दत्वमेव तत्र विशेषणं ब्रह्मत्वं तु लक्षितावच्छेदकमिति स्वीक्रियते एवं प्राप्ते अधीयते अत्र उपलक्षणं नाम ज्ञाप्य बहिर्भूतः ज्ञाप्य प्रतीत्युपायः ज्ञाप्य अंतर्भूतः
ज्ञाप्य प्रतीत्युपायः विशेषणम् ज्ञाप्य बहिर्भूतः ज्ञाप्य प्रतीत्युपायः उपलक्षणम् ज्ञाप्य अन्तर्भूतः ज्ञाप्य प्रतीत्युपायः विशेषणम् इति श्रुतप्रकाशिकायां वर्तते। इदं तस्माभिः गट्टीकृत्य स्थापनीयं। व्युत्पत्तिवादे विद्यमानत्वम् इति उक्तमस्ति। जटाभिस्तापसः इत्यत्र अविद्यमानः जटादिः उपलक्षणम् इत्युक्तम्। विद्यमानत्वस्य वर्तकत्वं विशेषणत्वम् इत्युक्तम्। अर्थस्तु एक एव। इदानीं भाष्यं पश्यामः। भाष्ये प्रथमतः विशेषणत्वपक्षः खण्डितः, अनन्तरम् उपलक्षणत्वपक्षः खण्डितः। समाधानकथनकाले प्रथमतः विशेषणत्वपक्षः समर्थनीयः, परन्तु भगवता किं कृतम्? उपलक्षणत्वपक्षः समर्थितः। कुतः चेत् उपलक्षणत्वपक्षे आदरः अधिकः भाष्यकारस्य। एकं समाधानम्। अन्ये एवं वदेयुः अव्यहितपूर्वत्वात् उपलक्षणत्वपक्षखण्डनस्य तत्र खण्डनं क्रियते इत्यपि केचित् समाधानं वदन्ति। तत्र उच्यते शब्दतः धीस्थतया सौविशिष्टप्रतीतौ हेतुभूतं विशेषणम् इति उभयथापि लक्षणत्वोपत्तिं वक्ष्यन् एकानेकस्वरूपाय स्थूलसूक्ष्मात्मने नमः इतिवत् चरमोक्तम् उपलक्षणपक्षं बुद्धिस्थतया प्रथमोपवादयितुं प्रतिजानीते इति। चरमोक्तमपि उपलक्षणपक्षं किमर्थं समर्थयति इति चेत् बुद्धिस्तत्वात् इति। वस्तुतः उपलक्षणपक्षे एव आदरः इति आचार्याः ब्रुवन्ति। एवं प्राप्ते अभिधीयते जगत्सृष्टिस्थितिप्रलयैः उपलक्षणभूतैः ब्रह्म प्रतिपत्तुं शक्यते न च उपलक्षणोपलक्ष्याकारव्यतिरिक्त आकारान्तर प्रतिपत्तेः ब्रह्मा प्रतिपत्तिः। तत्र उच्यते उपलक्षणम् उपलक्ष्याकारः तद्भिन्नः आकारस्तु न प्रतिपन्नः इति कृत्वा ब्रह्मणः कथं प्रतिपत्तिर्भवति इति प्रश्नः कृतः किल। समाधानं वदति उपलक्ष्याकारः अनवधिकातिशय बृहत्वं ब्रह्मणत्वञ्च बृहतेर्धातोः तदर्थत्वात् तदुपलक्षणभूताश्च जगज्जन्मस्थितिलयाः उपलक्षणभूताः। उपलक्ष्याकारकः अनवधिकातिशय बृहत्वं ब्रह्मणत्वञ्च बृहतेर्धातोः तदर्थत्वादिति पंक्तिरस्ति। अत्र श्रुतप्रकाशिकायाः तात्पर्यम् एवं वर्तते। बृहत्वं पूर्वप्रतिपन्नाकारः, निरतिशय बृहत्वम् उपलक्ष्याकारः, जगज्जन्मस्थितिलयाः उपलक्षणाः। अतः आकारान्तर अप्रतिपत्तिः नास्ति। बृहति ब्रह्मयति तस्मादुच्यते परं ब्रह्म बृहत्वात् ब्रह्मणत्वाच्च तद्ब्रह्मेति अभिधीयते इति निर्वचनं श्रुतिस्मृतिभ्यां लब्धम्। तत्र बृहतेर्धातोः तदर्थत्वादिति कुतः उक्तमिति चेत् अत्र रूढिरपि अस्ति। ब्रह्मशब्दस्य रूढिः परमात्मनि वर्तते। रूढिसहकृतः निरुक्तिविशेषः अत्र प्रदर्श्यते। न केवलं रूढिः, निर्वचनमपि वर्तते। अत्र बृहतिधातुना बृहत्वं ब्रह्मणत्वञ्च कथं लभ्यते इति चेत् बृहत्वं नाम स्वरूपतः गुणतश्च निरतिशयत्वं स्वरूपतः
गुणतश्च निरतशय बृहत्वं पुनः वदामि बृहत्वं स्वरूपतः गुणतश्च यत्र निरतिशयं भवति तत् भवति ब्रह्म। ब्रह्मणत्वं तत्र अंतर्गतं वर्तते। गुणगतबृहत्वमेव गुणगतबृहत्वे ब्रह्मणत्वम् अंतर्भवति। ब्रह्मणत्वं नाम ब्रह्मयति इति ब्रह्मणत्वं। स्वयं बृहत् भूत्वा अन्यानपि स्वसदृशं करोति, तदेव ब्रह्मणत्वम् इति। ब्रह्मणत्वं च गुणतो बृहत्वम् इति केचित् ब्रूयुः, तथा नास्ति। गुणतो बृहत्वं नाम गुणनिष्ठं बृहत्वं। गुणगतबृहत्वे ब्रह्मणत्वम् अन्तर्गतं। भगवः कल्याणगुणाः अनन्ता कल्याणगुणाः भगवतः, तत्र ब्रह्मणत्वमपि अन्यतमम्। स्वसमानतापादकत्वम्। अत्र पृच्छति कथं समन्वयः, यतः येन यदिति प्रसिद्धवन् निर्देशेन यथा प्रसिद्धि जन्मादि कारणम् अनूद्यते। यतः येन यत् इति प्रसिद्धवन् निर्देश क्रियते। प्रसिद्धवन् निर्देशेन तत्र प्रसिद्धवन् निर्देशेन किं लभ्यते, कुत्र प्रसिद्धिः इति प्रश्नः तिष्ठति। प्रसिद्धि कुत्र सदैव सौम्येन अग्रासीत् एकमेवाद्वितीयम् तदैक्षत बहुस्यां प्रजायेय तत्तेजो सजति इति एकस्यैव शब्दवाक्यस्य निमित्त उपादान रूप कारणत्वेन प्रसिद्धिः वर्तते। तदपि सदैवेदम् अग्रे अग्रे एकमेव आसीत् अन्वयः स्वयं भाष्यकारेण कृतः अस्ति। केचित् इदम् अग्रे सदैव आसीत् एकमेव अद्वितीयमिति व्याख्यानं कुर्युः। सदैवेदम् अग्रे एकमेव आसीत् इति उपादानत्वं प्रतिपाद्य अद्वितीयम् अधिष्ठान्तरं प्रतिषिध्य। अद्वितीय शब्देन अधिष्ठातंत्र प्रतिषेध क्रियते। एकम् इत्यनेन उपादानत्वम् उच्यते। एकशब्दस्य सूक्ष्मचेतना चेतन विशिष्टत्वम् अर्थः। एतादृश अर्थः कुत्र भवति इति प्रश्नः भवति। एकशब्दस्य सजातीय द्वितीयरहितत्वम् अर्थः। अत्रत्य सजातीय द्वितीयरहितत्वं सूक्ष्मचेतना चेतन विशिष्टत्वमेव। निखिल चेतना चेतन विशिष्टत्वेन रूपेण द्वितीयरहितत्वम् अत्र विवक्षितम्। तर्हि तु सूक्ष्म इति कथं लभ्यते? बहुविध प्रमाण सद्भावात् तद्व्यक्तित्वम् अत्र यद् एकत्वं वक्तव्यं तत् चेतना चेतन विशिष्टत्वेन सजातीय द्वितीयरहितत्वरूपमेव वक्तव्यम्। एकत्वं तद्व्यक्तित्वं तच्च सजातीय द्वितीयरहितत्वरूपं तच्च चेतना चेतन विशिष्टत्वेन रूपेण द्वितीय वस्तुराहित्यं तावत् लभ्यते। सूक्ष्मत्वं कथं लभ्यते इति चेत् बहुस्यां प्रजायेय इति अग्रे वर्तते। तद् अनुकूलतया तत्र उक्त प्रति बहुत्व प्रतिसम्बन्धि एकत्वं कीदृशं भवितुमर्हति? तत्रोक्त बहुत्व प्रतिसम्बन्धि एकत्वम् एतादृशमेव वक्तुं शक्यते। तत्र बहुत्वे वक्ष्यमाणे सति अत्र एकत्वशब्दः यथाश्रुततया यदि वर्ण्यते तर्हि बहुत्वं विरुध्येत। अतः एकत्वं सूक्ष्मचेतनाचेतन विशिष्टत्वं तच्च उपादानत्वरूपम्। एतत् सर्वं प्रतिषिध्य तदैक्षत बहुस्यां प्रजायेत तत्तेजो सजति इति एकस्यैव प्रतिपादनात् तदेव प्रतिषिध्य तदैक्षत बहुस्यां प्रजायेय इति उपपादनं कृत्वा एकस्यैव प्रतिपादनादिति इति
भविष्यत् ग्रंथेन एकत्वं प्रतिपादितम् निमित्तोपादान रूप कारणत्वेन एकस्यैव सच्चब्दवाच्यस्य निमित्तोपादान रूप कारणत्वेन अद्वितीय पंक्तिः एवं तथा नास्ति प्रसिद्धिः पुनः वदामि निमित्तोपादान रूप कारणत्वेन प्रसिद्धिः उच्यते निमित्तोपादान रूप कारणत्वेन प्रसिद्धिः तत्र वर्तते इति प्रतिज्ञा कृता निमित्तोपादान रूप कारणत्वेन प्रसिद्धिः तत्र कुत्र लभ्यते इति चेत् अद्वितीयमित्यनेन निमित्तस्य उपादान भिन्नत्वाभावः लब्धः तदैक प्रतिषिध्य अधिष्ठातन्त्रं प्रतिषिध्य उपादानत्वं तावत् अग्रे समर्थितं तदैक्षत बहुस्यां प्रजायेय इत्यनेन एकस्यैव प्रतिपादनात् प्रसिद्धिर्लभ्यते निमित्तोपादान रूप कारणत्वेन प्रसिद्धिः एकस्यैव प्रतिपादनात् लभ्यते तस्मात् यन्मूलात् जगज्जन्मस्थितिलया तद्ब्रह्मेति इति तदैक्षत बहुस्यां प्रजायै इत्यत्र रामकृष्णादिरूपेण बहुभवनं नास्ति जगद्रूपेण बहुभवनम् इति प्रदर्शितम् तेन उपादानत्वं विशदीकृतम् एकस्यैव अधिष्ठातन्त्ररहितस्य एकत्वम् इति उक्तं तस्य परिणामः उक्तः अग्रे तेन किं जातम् अभिन्न निमित्तोपादानत्वेन रूपेण प्रसिद्धिः सदैव इति वाक्ये लब्धम् प्रसिद्धिर्लब्धा तस्मात् यन्मूला जगज्जन्मस्थितिलया तद्ब्रह्मेति जन्मस्थितिलया स्वनिमित्त उपादानभूतं वस्तु ब्रह्मेति लक्षयन्ति ज्ञातं वा जगन्निमित्तोपादानता क्षिप्त सर्वज्ञत्व सत्यसंकल्पत्व विचित्र शक्तित्वादि आकार बृहत्वेन प्रतिपन्नं ब्रह्मेति च जन्मादीनां तथा प्रतिपन्नस्य लक्षणत्वेन न आकारान्तर अप्रतिपत्ति रूप अनुपत्तिः इदम् अत्र पश्यामः यथा प्रसिद्धि जन्मादि कारणम् अनुद्यते इत्युक्तम् एवञ्च पूर्वं प्रसिद्धिः अस्ति किं प्रसिद्धि का प्रसिद्धिरस्ति अभिन्न निमित्तोपादानत्वेन प्रसिद्धिरस्ति तथा च किम् आयातम् इति चेत् अभिन्न निमित्तोपादानत्वं पूर्वप्रतिपन्नाकारः इति पूर्वप्रतिपन्नाकारः इति अभिन्न निमित्तोपादानत्वेन आक्षिप्तम् अभिन्न निमित्तोपादानत्वं तावत् सदैव इति वाक्ये लब्धम् अभिन्न निमित्तोपादानत्वं सदैव इति वाक्येन लब्धम् तेन आक्षिप्तः धर्मः कः सर्वज्ञत्वादि सर्वज्ञत्वं सत्यसंकल्पत्वं विचित्रशक्तिमत्वं च एतत् सर्वं विना अभिन्न निमित्तोपादानत्वं भवितुमर्हति वा कुलालादे तद्दृष्टं वा तथा नास्ति एतादृश बृहत्वेन प्रतिपन्नं ब्रह्म प्रतिपन्नं ब्रह्म पूर्वप्रतिपन्नाकारो लब्धः तृतीयाकारो लब्धः तादृश आकारविशिष्टं ब्रह्म तत्र जन्मादिकम् उपलक्षणं भवन्ति कस्मिन् आकारे उपलक्षणं भवन्ति निरतिशय बृहत्वे ज्ञातं वा तत्र सर्वज्ञत्वादयः धर्माः पूर्वप्रतिपन्नाकाराः सर्वज्ञत्वादयः धर्माः पूर्वप्रतिपन्नाकाराः तादृश आकारविशिष्टे वस्तुनि
अनवधिकाशय बृहत्वं ब्रह्मणत्वम् उपलक्ष्यम् इत्युच्यते। अत्र प्रश्नः भवतां भवेत्, किं एतत् सर्वम् आक्षिप्तम् इत्युक्तौ सर्वं पूर्वप्रतिपन्नं भवति चेत् अत्र किम् उपलक्ष्यं वर्तते? अभिन्ननिमित्तोपादानत्वं तत्र उक्तम्। तेन आक्षिप्त सर्वज्ञत्वादिकं पूर्वप्रतिपन्नाकारः इत्युच्यते। पूर्वप्रतिपन्नाकारः इत्युच्यते सर्वज्ञत्व सत्यसंकल्पत्व विचित्रशक्तियोगापेक्षया अतिरिक्तः कः धर्मः अत्र भवता नूतनतया वक्ष्यते इति। तत्र एवं वदति, जगत्कारणत्व उपयोगिनः सर्वज्ञत्वादयः धर्माः, ते धर्माः अत्र पूर्वप्रतिपन्नाकाराः जाताः। तादृश आकार विशिष्टे ब्रह्मणि वस्तुनि जगज्जन्मादि कारणत्वेन रूपेण उपलक्षणेन निरतिशय बृहत्वं ब्रह्मणत्वं च उपलक्ष्यते इत्युच्यते। श्रुतप्रकाशिकायाम् एवम् उक्तमस्ति, उपलक्ष्याकार एकदेशभूतं बृहत्व ब्रह्मणत्वमात्रं पूर्वप्रतिपन्नाकारः, निरतिशय बृहत्वं निरतिशय ब्रह्मणत्वं च उपलक्ष्याकारः इति। उपलक्ष्याकारः इति अत्र किञ्चित् द्रष्टव्यं। सदैव सौम्यनमग्रादि एकमेवाद्वितीयम् इत्यस्ति किल, तत्र जगज्जन्म अभिन्ननिमित्तोपादानत्वं लब्धं किल, तदपेक्षया अत्र किं जगज्जन्मादिकारणत्वम् उपलक्षणं विशिष्टं लब्धं भवताम्? उत्पत्तिकारणत्वमेव लब्धं सदैव। कुत्र? सदैव मूलः तत्र लयकारणत्वादिकमस्ति, परन्तु अस्मिन् वाक्ये नास्ति। जगजन्मादिकारणत्वं मिलित्वा उत्पत्तिकारणत्वमस्ति, स्थितिकारणत्वं लयकारणत्वं च नास्ति। अस्मिन् वाक्ये न सन्ति। तदपि वक्तुं शक्यते। तर्हि प्रश्नः भवति, तत् सम्पूर्णं प्रकरणं न पठितं वा? सम्पूर्णं प्रकरणं न पठितं वा? सम्पूर्णं प्रकरणं पठितं चेत् तत्र तु एवं समाधानं भवति, सर्वं तत्र लब्धमस्ति, किं न लब्धं वर्तते इति चेत् एकं समाधानं सदैव सौम्यमग्रादि एकमेवाद्वितीयम् इति वाक्यमात्रं स्वीकर्तव्यम्। तन्मात्रं स्वीकर्तव्यं। सर्वं प्रकरणं पठितं चेत् अत्र प्रश्नः नास्त्येव। तत्र सर्वज्ञत्वादिकं लब्धं, तथापि इदं सर्वज्ञत्वादिकं तत् पुष्कलतया ज्ञातव्यं चेत् यतो वा इमानि भूतानि जायन्ते इत्यस्ति किल, इमानि भूतानि जायन्ते जीवन्ति अभिसंविशन्ति इति कथनेन किं भवति? कार्त्स्नेन जगत्कारणत्वम् अत्र उक्तमस्ति। तत्रापि कार्त्स्नेन जगत्कारणत्वे उक्तमस्ति, नास्ति च न, तथापि अत्र स्पष्टीक्रियते इति एकं समाधानं वक्तुं शक्यते। अथवा तत्र आक्षिप्ताः सर्वज्ञत्वादयः सन्ति तथापि तत्र अनन्तर्गताः अपि केचित् अंशाः अत्र निरतिशय बृहत्वशब्देन निरतिशय ब्रह्मणत्वशब्देन उच्यन्ते। तत्र मोक्षप्रदत्वादिकं नोक्तं सद्विद्यार्थेन एकैकस्मिन् प्रकरणे नोक्तम् इत्यर्थः। तत्र आलोच्यते चेत् लभ्येत, एकत्रैव न लब्धम् इत्यर्थः। नाम अत्रापि अर्थबद्धः एव लभ्यते इति किमिति? मोक्षप्रदानत्वादिकमपि उच्यते निरतिशय बृहत्वम् इत्यस्ति किल, अर्थात् उच्यते इति न, उपलक्ष्याकारः इत्युक्तौ तत् तत्र वाक्यार्थः न भवति सः। यत्र अयं सारसः स देवदत्तकेदारः इति वदति किल, वदतु, तत्रापि सारसपक्षिसम्बन्धः उपलक्षणः। देवदत्तकेदारत्वम् अन्यत् सारसपक्षिसम्बन्धः अन्यः। सारसपक्षिसम्बन्धज्ञाने
देवदत्त केदारत्वं न विषय किल विषयश्चेत् उपलक्षण उपलक्ष्य भाव एव न भवति तद्वत् अत्रापि वक्तव्यम् अत्र पश्यन्तु श्रुतप्रकाशिकां पठामि निरतिशय बृहत्वं निरवधिक बृहत्वं च स्वरूपतो गुणतः विभूतितश्च अनवधिक बृहत्वं बृहत्व ब्रह्मणत्व विशेषः उपलक्ष्यः इत्युक्तं भवति ततश्च उपलक्ष्याकार एकदेशभूतं बृहत्व ब्रह्मणत्व मात्रं पूर्व प्रतिपन्नाकारो भवति इति फलितं लोके तथा दर्शनात् देवदत्त केदारत्वं हि उपलक्ष्यं न च देवदत्त संबन्धित्व मात्रं घटपटादिषु अतिप्रसंगात् तदेकदेशभूत केदारत्व मात्रेण च पूर्व प्रतिपत्तिः तस्मात् उपलक्ष्य एकदेशभूत बृहत्व ब्रह्मणत्वाकारेण पूर्व प्रतिपत्तिः अनवधिकादिशे बृहत्वं ब्रह्मणत्वम् उपलक्ष्यमित्यभिप्रायेण हि अनवधिकादिशे बृहत् ब्रह्मणं चेत्युक्तमिति उक्तम् अत्र अन्वयः त्रिधा उक्तः वक्ते श्रुतप्रकाशिकायाम् अयमर्थः अस्माभिः स्वीक्रियते जगज्जन्मादीनां विशेषणतया लक्षणत्वेपि न कश्चित् दोषः जगज्जन्मादीनां विशेषणतया लक्षणत्वपक्षोऽपि स्वीक्रियताम् कोऽपि दोषः नास्ति इति लक्षणभूतान्यपि विशेषणानि स्वविरोधि व्यावृत्तं वस्तु लक्षयन्ति लक्षणभूतान्यपि वस्तूनि स्वविरोधि व्यावृत्तं वस्तु लक्षयन्ति देवदत्त श्यामो युवा इत्यत्र स्वविरोधि व्यावृत्तं वस्तु स्वविरोधि व्यावृत्तं तदेव श्रुतप्रकाशिकायां पूर्वमुक्तम् इदानीमपि उच्यते तत्र नियत भिन्नाश्रय विशेषणाश्रयाद् व्यावृत्तं स्वविरोधि व्यावृत्तम् इत्यस्य स्वविरोधि व्यावृत्तं विरोधि शब्दस्य नियत भिन्नाश्रयत्वम् अर्थः विरोधित्वं नियत भिन्नाश्रयत्वं नियत भिन्नाश्रयाणि यानि विशेषणानि तदाश्रयाद् व्यावृत्तं भवति स्वविरोधि व्यावृत्तं वस्तु लक्षयन्ति तत्र स्वविरोधि व्यावृत्तं स्वविरोधि नियत भिन्नाश्रय विशेषणान्तरं तद्व्यावृत्तं तदनाश्रयं वस्तु लक्षयन्ति नियत भिन्नाश्रयाणि यानि विशेषणानि स्वं खण्डत्वं नियत भिन्नाश्रयाणि इत्यनेन मुण्डत्वं पूर्णशृङ्गत्वं वा स्वीक्रियतां तत् तदाश्रयत्वेन वस्तु लक्षयन्ति अज्ञातस्वरूपे वस्तुनि एकस्मिन् निलक्षयिषितेऽपि परस्पर अविरोधि अनेक विशेषण लक्षणत्वं न भेदमापादयति अज्ञात स्वरूपम् एकं वस्तु तस्मिन् वस्तुनि लिलक्षयिषितेऽपि ब्रह्मणि लिलक्षयिषितेऽपि परस्पर अविरोधि अनेक विशेषण लक्षणत्वं परस्पर अविरोधि नियत भिन्नाश्रयत्व अभाववन्ति नियत भिन्नाश्रयत्व अभाववन्ति अनेक विशेषणानि तेषां लक्षणत्वं भेदम् आश्रयभेदं न आपादयति विशेषणानाम् एकाश्रयतया प्रतीते एकस्मिन्नेव उपसंहारात् विशेषणानाम् एकाश्रयतया प्रतीतिः केन धर्मिवाचकपद ऐक्यात् तदेव पूर्वमुक्तं यज्जातीय विशेषणानां नियमेन न दृष्टं भिन्नाश्रयत्वं यत्र न दृष्टं
परोक्षत्वेऽपि तज्जातीय परोक्षत्वेऽपि तज्जातीय विषयाणां धर्मवाचिकवद ऐक्ये सति न धर्मभेदापादकत्वम् परोक्षत्वेऽपि तज्जातीय विषयाणां न धर्मभेदापादकत्वम् तदेव अत्र उच्यते विशेषणानाम् एकाश्रयतया प्रतीतेः एकस्मिन्नेव उपसंहार खण्डत्वादयस्तु विरोधादेव व्यक्तिभेदम् आपादयन्ति अत्र च कालभेदेन जन्मादीनां न विरोधः कथम् एकस्मिन् समये जन्मस्थितिलय कारणत्वं भवति कालभेदेन विरोधः न भवति अत्र त्रयाणां कथं लक्षणत्वम् इति तत्र एवम् उच्यते मया उक्तं किल तत्र त्रयाणां त्रयः कर्तारः इति शङ्काव्यावृत्त्यर्थम् त्रयाणां त्रयः कर्तारः इति शङ्काव्यावृत्त्यर्थं त्रीणि मिलितानि लक्षणानि एककालावच्छेदेन लक्षणानि इति नार्थः किन्तु सर्वदापि यत्किञ्चित् जनयति यत्किञ्चित् पालयति यत्किञ्चित् रक्षति रक्षयति एवमेवं तत्र त्रयाणापि लक्षणत्वं नाम एककालावच्छेदेन लक्षणत्रये विशिष्टत्वम् इति नार्थः मिलितं लक्षणम् इति पक्षे किं प्रयोजनं त्रयाणां त्रयः कर्तारः इति शङ्काव्यावृत्तिः प्रयोजनम् सत्यं कालभेदम् इत्युक्तौ इदानीं तु सत्यमपि नास्ति लयोपि नास्ति इदानीं तु रक्षणकालश्चेत् जगत्कर्तृत्व जगत्समहर्तृत्व रूपलक्षणद्वयं तु इदानीं नास्ति इति वा अथवा यत्किञ्चित् तु जनयत्येव सर्वदा प्रश्नः कः समाधानं प्रश्नः कः आगत्य जन्म स्वीकरोतु सृष्टिः आरम्भसृष्टिः स्वीकरोतु तर्हि इदानीं तु नास्ति खलु तल्लक्षणं ब्रह्मणि इदानीं तु अण्डशक्तिः वा किमपि नास्ति तत्र प्रकृतितः तमसः विभज्य भगवान् सृजति किल सः कश्चित् कालः इदानीं स्थितिकालः अनन्तरं लयकालः भिन्नभिन्नकाले त्रीणि कार्याणि करोति तावदेव इदानीं तु मध्ये यदि तत्सर्वं त्यजतु इदानीं तु केवल स्थितिकारणस्वरूपेण द्वितीयं लक्षणमेव इदानीम् अन्वयति भवतु तेन किमस्ति इति एकं समाधानम् अथवा मया भवतां सविधे पूर्वमेव उक्तम् सूक्ष्मचेतनाचेतनविशिष्टत्वेन स्थूलचेतनाचेतनविशिष्टत्वेन अयं कार्यकारणभावः यः अस्ति इदानीमपि समन्वयति तत्र प्रदर्शनार्थम् अग्रे तथा व्याख्यानम् उक्तमस्ति इदानीं कपालत्वाद्यवस्थादिकं स्वीकुर्मश्चेदपि तत्रापि सूक्ष्मत्व स्थूलत्वादिकं तत्र अपेक्षितं वक्तुं शक्यते अस्माकं दृष्ट्या यतो वा इमानि भूतानि जायन्ते इत्यादि कारणवाक्येन प्रतिपन्नस्य जगज्जन्मादिकारणस्य ब्रह्मणः सकलेतरं व्यावृत्तं स्वरूपम् अभिधीयते सत्यं ज्ञानमनन्तं ब्रह्म इति एतद् कारणवाक्येन प्रतिपन्नं जगज्जन्मादिकारणं ब्रह्म तस्य स्वरूपं परिशोध्यते सत्यं ज्ञानमनन्तं ब्रह्म इति वाक्येन तत्र सत्यपदं निरुपाधिकसत्तायोगी ब्रह्म आह निरुपाधिकसत्तायोगी इत्यस्य अर्थः तत् सत्ता इदानीं संसारिणः वर्तन्ते अचेतनपदार्थाः सन्ति विकारास्पदभूतानि अचेतन वस्तूनि सन्ति किल तत्र विकारास्पदत्वं पुनः वदामि निरुपाधिकसत्तायोगी ब्रह्म आह इत्यस्ति निरुपाधिकसत्तायोगित्वम् अचेतनपदार्थस्य नास्ति तत्संसृष्टचेतनस्यापि नास्ति संसारिणः अपि नास्ति यतः अचेतनपदार्थानां निरुपाधिकसत्ता नास्ति किं नाम निरुपाधिकसत्त्वं निरुपाधिकसत्ता इत्यस्य निर्विकारत्वम् इत्यर्थः निरुपाधिकसत्ता इत्यस्य निर्विकारत्वम् इत्यर्थः निर्विकारत्वं तावत् स्वरूपे अचेतनेषु नास्ति चेतनेषु धर्मद्वारा निरुपाधिकसत्ता नास्ति चेतनेषु संसारिषु इदानीन्तन धर्मभूतज्ञान विकासः
तावत् सम्पूर्णः नास्ति। कर्मण संकुचितस्वभावः भवति चेतनः संसारी इदानीम्। अतः निरुपाधिकसत्तायोगित्वं संसारेषु नास्ति। निरुपाधिकसत्तायोगित्वं अचेतनपदार्थेषु नास्ति। अचेतनाः तत्संसृष्टाः संसारिणश्च व्यावृताः। नामान्तरभजन अर्घ अवस्थान्तरयोगेन तयोः निरुपाधिकसत्तायोगरहितत्वम् तदेव सम्यक् वदति। अत्र निरुपाधिकसत्ता शब्दस्य निरुपाधिकसत्ता इति निर्विकारत्वम् इत्यर्थः। सोपाधिकसत्ता इत्यस्य विकारः इत्यर्थः। तत्र किं भवति, घटः वर्तते, घटः नष्टे सति कपालो भवति, कपालिका भवति, चूर्णं भवति। तत्र सत्ता तावत् प्राकृतपदार्थस्य सोपाधिकी वर्तते। उपाधिशब्देन तत्र तत्र हेतु सन्निधानं, तत्र हेतु सन्निधाने सत्ता भिद्यते। कदाचित् कपालत्वा अवस्था विशिष्टं, कदाचित् चूर्णत्व विशिष्टं भवति एकमेव वस्तु। सोपाधिकसत्ता, उपाधि प्रयुक्त सत्ता सोपाधिकसत्ता इत्युच्यते। श्रुतप्रकाशिकायाम् उक्तं पश्यन्तु। केनापि परिणाम विशेषेण तत्तदवस्थस्य सत्ता सोपाधिकसत्ता। परिणाम विशेषेण इत्युक्तम्। केनापि परिणाम विशेषेण तत्तदवस्थस्य सत्ता। मया हेतु सन्निधानेन इत्युक्तम्। परिणामहेतुभूतेन इत्यर्थे मया परिणामशब्दः स्वीकृतः। अतः परिणाम विशेषेण परिणाम हेतुना। यतः परिणामः एव अवस्था। केनापि परिणामेन तत्तदवस्थस्य तत्तत्परिणाम विशिष्टस्य या सत्ता वर्तते सा सत्ता सोपाधिकसत्ता। परिणामेन जन्यत्वं, परिणाम हेतुना, केनापि परिणाम हेतुना तत्तदवस्था विशिष्टस्य या सत्ता सा सत्ता सोपाधिकसत्ता। अथवा परिणामेन इत्यस्य यथाश्रुतार्थः स्वीकर्तव्यः चेत् पूर्वपरिणामेन इत्यर्थः। घटत्व अवस्थाख्यः यः परिणामः स परिणामः कपालत्वावस्थां प्रति कारणमिति यदि स्वीक्रियते तर्हि हेतुभूतेन परिणामेन इति वक्तव्यम्, पूर्वपरिणामेन इति वक्तव्यम्। कथचित् भवतु तेन विकारास्पदम् अचेतनं तत्संसृष्टश्चेतनश्च व्यावृत्तः। नामान्तरभजनार्घ अवस्थान्तरयोगेन तयोः निरुपाधिकसत्तायोग रहितत्वात् नित्य असंकुचित ज्ञानैकाकारं ब्रह्म आह इत्यत्र नित्यत्वं संकुचितत्वाभावे अन्वेति। नित्यः यः संकुचितत्वाभावः, नित्यः यः संकोचाभावः, तद्विशिष्टं ज्ञानमेव एकः आकारः यस्य। मुक्तस्य तावत् संकोचाभावविशिष्टं ज्ञानं वर्तते, आकारः वर्तते, परन्तु अयं संकोचाभावो नित्यो नास्ति। पूर्वं तस्य ज्ञानं संकुचितम् अभवत्। इतः परम् अनन्तपदं देशकालवस्तुपरिच्छेदरहितं स्वरूपमाह इत्यनेन नित्याः व्यावृत्ताः। नित्यानां देशपरिच्छेदः वर्तते। नित्याः अणवः सवयस इव ते नित्यनिर्दोषगन्धाः इति आगमे प्रतिपादितम्। सवयस इव ते, सवयसः भगवान् यथा वर्तते तथा ते सन्ति। अनन्तगरुडविषक्सेनादयः
तत्र तेषां तावत् नित्यत्वम् परन्तु अणुत्वमेव देशपरिच्छेदः वर्तते कालपरिच्छेदरहितत्वं तु भवेत् जीवानां सर्वेषाम् अन्यत् किं नास्ति वस्तुपरिच्छेदरहितत्वं नास्ति वस्तुपरिच्छेदरहितत्वं नाम किम् सर्वान्तर्यामित्वं वस्तुपरिच्छेदरहितत्वं तत् समीचीनं सर्वशब्दवाच्यत्वं तदपि समीचीनं मया अन्यत् किमपि उक्तमस्ति सुलभतया अनन्तकल्याणगुणविशिष्टम् इयद्गुणकः इयद्विभूतिमान् इति परिच्छेदः स वस्तुपरिच्छेदः तद्रहितः इति वरदरायणभट्टारकैः उक्तम् तद् आचार्यैः अङ्गीकृतमपि सुलभतया वक्तव्यं चेत् सर्ववस्तुसामानाधिकरण्य अर्हत्वम् अयमयं नेति प्रतीतिः विषयत्वाभावः ज्योतिंषि विष्णुः इत्यादौ तद्दृष्टमस्ति अयमयं न ज्योतिंषि विष्णुः भुवनानि विष्णुः इत्यस्ति किल जगच्च सः इत्यादौ अस्ति तत्र किं भवति ब्रह्म घटो न ब्रह्म पटो न इति व्यवहारः नास्ति विशेष्यतया ब्रह्म स्थापनीयं ब्रह्म घटो न ब्रह्म पटो न इति व्यवहारः न भवति अतः सर्ववस्तु अन्तर्यामित्वात् तस्य सर्वशब्दवाच्यत्वं तस्य वर्तते परन्तु सर्वशब्दवाच्यत्वम् इति न वक्तव्यं सामान्यतः उच्यते चेत् तद् न वस्तुपरिच्छेदरहितत्वं वस्तुपरिच्छेदरहितत्वं नाम अयमयं नेति प्रतीति अनर्हत्वं सर्ववस्तु सामानाधिकरण्य व्यपदेश अर्हत्वम् इति पूर्वं मया उक्तम् इदं मया नोक्तं परन्तु इयद्गुणकः इयद्विभूतिमान् इति वस्तुपरिच्छेदरहितत्वम् इति परिच्छेदरहितत्वम् सगुणत्वात् स्वरूपस्य पश्यतु सगुणत्वात् स्वरूपस्य स्वरूपेण गुणैश्च आनन्त्यम् भाष्ये अनन्तशब्दार्थवर्णने स्वरूपेण गुणैश्च आनन्त्यम् इति प्रतिपादितं सम्यक् ज्ञातव्यमत्र यतः सर्ववस्तु सामानाधिकरण्य व्यपदेशार्हत्वं सामानाधिकरण्यार्हत्वम् इत्यादिकं लिखन्ति वरदनारायणभट्टारके इत्युक्तं यद्विभूतिमान् यद्गुणकः इत्यादि परिच्छेदरहितत्वम् इति लिखितं तदपि अस्माभिः स्वीक्रियते इति आचार्यैरुक्तं कुतः उक्तम् अनन्तकल्याणगुणविशिष्टत्वे पर्यवस्यति तद् किमर्थं तैः अङ्गीकृतं भाष्ये वर्तते स्वरूपेण गुणैश्च आनन्त्यम् सगुणत्वात् स्वरूपस्य स्वरूपेण गुणैश्च आनन्त्यम् गुणशब्दः तत्र प्रयुक्तः वर्तते अतः अनन्तशब्दार्थे गुणस्य अन्तर्भावः वर्तते तेन पूर्वद्वयव्यावृत्त कोटिद्वयविलक्षणाः सातिशयस्वगुणाः तेन वस्तुपरिच्छेद रहितत्वं नित्येषु नास्ति इति प्रतिपाद्यते नित्याः व्यावृत्ताः विशेषणानां व्यावर्तकत्वात् अत्र कश्चित् प्रश्नः तर्हि अनन्तमित्येव उच्यतां सत्यं ज्ञानम् इति मास्तु इति चेत् बुद्ध्यारोहक्रमेण श्रुतिः तत्र दलानि प्रायुङ्क्त तत्र श्रुतिः तथा प्रयुङ्क्ते तत्र किं कुर्मः ततः सत्यं ज्ञानमनन्तं ब्रह्म इत्यनेन वाक्येन जगज्जन्मादिना अवगतस्वरूपं वस्तु सकलेतरवस्तु विसजातीयमिति लक्ष्यते इति न अन्योन्याश्रयणम् अत्र द्रष्टव्यम् न अन्योन्याश्रयणम् इत्युक्तम् जगज्जन्मादिना अवगतस्वरूपं वस्तु सकलेतरवस्तु विसजातीयमिति लक्ष्यते जगज्जन्मादिकारणत्वेन अवगतं वस्तु निरतिशय बृहत्व ब्रह्मणत्व विशिष्टं वस्तु तस्य सकलेतर वैजात्यमात्रं प्रतिपाद्यते सत्यादिवाक्येन प्रतिपन्ने वस्तुनि जगज्जन्मादिवाक्यं यतो वायुमाने भूतानि इति वाक्यं लक्षणं प्रतिपादयति इति न एतेन प्रतिपन्ने वस्तुनि सकलेतर वैजात्यं प्रतिपाद्यते सत्यज्ञानादिवाक्येन एवञ्च अस्माभिः त्रयः अंशाः द्रष्टव्याः
एकः अंशः सदैवेति वाक्येन अभिन्ननिमित्तोपादानत्वं लब्धम्। अभिन्ननिमित्तोपादानत्वेन आक्षिप्तं सर्वज्ञत्वादिः आक्षिप्त अभिन्ननिमित्तोपादानत्वेन आक्षिप्तः सर्वज्ञत्वादिः अयं च सर्वज्ञत्वादिः निरस्य बृहत्व ब्रह्मणत्व एकदेशः अतः पूर्वप्रतिपन्नाकारः भवति। तद्विशिष्टे ब्रह्मणे अयम् उपलक्ष्याकारः निरस्य बृहत्व ब्रह्मणत्वरूपः उपलक्ष्याकारः यतो वा इमानि भूतानि इति वाक्येन समर्प्यते। उपलक्ष्याकारः यतो वा इमानि भूतानि इति वाक्यप्रतिपन्नेन उपलक्षणेन जगज्जन्मादिरूपेण उपलक्षणेन समर्प्यते इति एकः विषयः। सत्यादिवाक्यैः साकम् अन्योन्याश्रयः अस्ति वा इति चेत् अन्योन्याश्रयः नास्ति। जगज्जन्मादिकारणत्वेन प्रतिपन्नं वस्तु निर्दिश्य सत्यं ज्ञानमनन्तं ब्रह्म इति शोधनं करोति, सकलेतर वैजात्यं प्रतिपादयति इति स्थितिः। इतः परं तत्र प्रश्नाः केचित् सन्ति। उपलक्षणत्वं विशेषणत्वम् इति उभयं किमर्थम्, पक्षद्वयं किमर्थम्, का अनुभूतिः, एकस्य उपलक्षणत्व विशेषणत्वं च कथं सम्भवति ज्ञातं वा। ज्ञाप्यप्रति तत्तद्भूतत्वे सति व्यावर्तकत्वं विशेषणत्वं तद्भिन्नत्वम् उपलक्षणत्वम् उभयम् एकत्र कथं भवति। अनन्तरं उपलक्ष्याकारः निरतिशय बृहत्वं ब्रह्मणत्वं च इत्युक्तं किल। पूर्वप्रतिपन्नाकारः आक्षिप्तः सर्वज्ञत्वादिः इत्युक्तं भाष्ये। तत्र इतोपि विचार्यांशः वर्तते। कियान् अंशः एकदेशः, पूर्णांशः कः। अतः पूर्वप्रतिपन्नाकारविषये इतोपि वक्तव्यमस्ति।